ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षे पुत्री प्रवरवपुषा देवभवता हते शोकक्रोधक्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदति प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्रात् अहरतदिवन् त्वामगणयन् निहन्तुं त्वान् भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् भियायातं मत्वा स खलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणिरधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि गतस्त्वद्भक्तानां वरद परमुदाहरणताम् सुरारीणां हास्यन्तव चरणदास्यन्निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम् गुरुप्रोक्तं चासाविदमिदमभद्राय दृढमित्यपा कुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टेऽथ तनये भवद्भक्तिवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धस्तु बहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनशनकराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नै विभो त्वयि न स्यात्त्वात् किमपि त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरम् रुषान्धः प्राहैना कुलहतककस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलम् स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकल जगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः
पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडयमा इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चविंशतितमं दशकम् नरसिंहावतारवर्णनम्। स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आहूनज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात् दैत्ये दीक्षु विसृष्टचक्षुषि महासंरम्भिणिस्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो किं भीषणमेतदद्भुतमिति उद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोक्ररोम विकसद्वर्ष्मा समाजृम्भथाः तप्तस्वर्णसवर्णघूर्णदतिरूक्षाक्षं तटाकेसर प्रोत्कम्प प्रणिकुम्बिताम्बरमहोजीयात वेदौ वपुः व्याप्तौ व्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमान् सुमहादंष्ट्रायुगोटामरम् उत्सर्पत्वलिभङ्गभीषणहनु हृस्वस्तस्वीयस्तरग्रीवं पीवरदोषतोद्गतनखक्रूरांशुदूरोल्बणम् व्योमोल्लङ्घिघनाघनोपमघनप्रध्वाननिर्धावितस्पर्धालुप्रकरन् नमामि भवतस्तन्नारसिंहौ वपुः नूनौ विष्णुरयन्निहन्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्तमधृता दोर्भ्यां पृथुभ्याममुम् वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतन्त्वामहो भ्राम्यन्तन्दितिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्याञ्जवात् द्वारे थोरुयुगे निपात्य नखरान् दुःखाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगलत्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहु जगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुलौ व्यालोलशैलोत्करम् प्रोत्सर्पत्खचरं चराचरमहो तुस्थामवस्थां दधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम् त्वां मध्ये सभिमद्धरोषमुषितं दुर्वार गुर्वारवम् अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं
करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि तेनिथवरल्लोकाय चानुग्रहम् एवन्नाटितरौद्रचेष्टित विभो श्रीतापनीयाभितश्रुत्यन्तस्फुटगीत सर्वमहिमन्नत्यन्त शुद्धाकृते तत्तादृन्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वा मया त्वाहि मा इति श्रीमन्नारायणीये नरसिंहावतार वर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते